तस्मात् ज्ञात सर्वहुतरि च सामानि जग्निरे छन्दांसि जग्निरे तस्माद्यदुस्तस्माद् जायत स्वाहा। बोलिए यज्ञ नारायण भगवान की जय। अब सभी कोई आहुति कर सकते हैं। बोले लंबोदर महाराज की जय। गजाननं भूत गणादि सेवितं कपित्थ जम्बू फलचारु भक्षणम् उमासुतं शोक विनाशकारकं नमामि विघ्नेश्वर पाद पंकजम। ओम गंगणपते नमः स्वाहा। ओम गंगणपते नमः स्वाहा। ओम गंगणपते नमः स्वाहा। ओम गौर्यै स्वाहा। ओम गौर्यै स्वाहा। ओम गौर्यै स्वाहा। ओम सूर्याय स्वाहा। ओम बुधाय स्वाहा। ओम शुक्राय स्वाहा। ओम गुरुवे स्वाहा। ओम भौमाय स्वाहा। ओम सोमाय स्वाहा। ओम संसनिश्चराय स्वाहा। ओम कंकेतवे स्वाहा। ओम रांगरावे स्वाहा। ओम वरुणाय स्वाहा। ओम वरुणाय स्वाहा। ओम वरुणाय स्वाहा। ओम अग्ने स्वाहा। ओम वायवे स्वाहा। आचमनीयं जलं समर्पयामि। तस्मादस्वा अजायन्त एके चोभयादता गावो हजगिरे तस्मात् तस्मात् जाता अजावया स्वाहा। तम यज्ञं बर्हिषि प्रोक्षण पुरुखं जातमकृतः तेन देवा अयजन्त साध्यारिखयस्य स्वाहा। यद पुरुखं व्यददु कथिता व्यकल्पयन मुखं किमस्यासिद किं बाहु किमूरुपादा उच्यते स्वाहा। ब्राह्मणोऽस्य मुखमासीद बाहु राजन्न कृताः उरु तदस्य यद्वैश्य परभ्यां गुं शूद्रो अजायत स्वाहा। तस्मात् ज्ञात सर्वहुतरि च सामानि जग्निरे छन्दांसि जग्निरे तस्माद्यदुस्तस्मादजायत स्वाहा। तस्मादस्वाजायन्त एके चोभयादत गावो हजगिरे तस्मात् तस्मात् जाता जावय स्वाहा। तम यज्ञं बर्हिषि प्रोक्षण पुरुखं जातमकृतः तेन देवाय जन्त साध्यारिखयस्य स्वाहा। यद पुरुखं व्यददु कथिता व्यकल्पयन् मुखं किमस्यासिद किं बाहु किमूरुपाद उच्यते स्वाहा। ब्राह्मणोऽस्य मुखमासीद बाहु राजन्न कृताः उरु तदस्य यद्वैश्यः पद्भ्यां गुं शूद्रो अजायत स्वाहा। चंद्रमा मनसो जातश्चक्षु सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत स्वाहा। नाभ्या आसीदन्तरिक्षगुं शिष्णोध्योः समर्थता परभ्यां भूमिर्दशा श्रोत्रात् तथा लोकान् अकल्पयन्न स्वाहा। यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तु सासिदाज्यं गृह्मैत्म शरद्धवि स्वाहा। सप्तास्यासन परिधयस्त्रि सप्त समिधा कृताः देवाजद्गन्तनवानबन्धन स्वाहा। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नति हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवा स्वाहा। जलेन शीतलकण्णेन प्राणार्थे उत्तरापोषणार्थे आचमनीयं जलं समर्पयामि। बोलिए यज्ञ नारायण भगवान की। आप लोग को कम पड़ेगा और लेते जाएंगे ना। हाँ, 5 मिनट। पुलिस वृंदावन बिहारी लाल की जय। कस्तूरी तिलकं ललाट पटले वक्षस्थले कौस्तुभं नासाग्रे वरमौक्तिकं करतले वेणुकरे कङ्कणं सर्वाङ्गे हरिचन्दनं सुललितं कंठे च मुक्तावली गोपस्त्री परिवेष्टितो विजयते गोपाल चूड़ामणि। श्री वृंदावन बिहारी लाल की जय। ओम क्लीं देव काम बीजक्षरोमणि श्री गोपालो महीपाला सर्व वेदांग पारग स्वाहा। धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिर्शास्ता प्रहर्ता विश्वतोमुखः स्वाहा। आदिकर्ता महाकर्ता महाकालः प्रतापवान् जगज्जीवो जगद्धाता जगद्भर्ता जगदवधु स्वाहा। मत्स्यो भीमा कुहुभर्ता हर्ता वाराह मूर्तिमान नारायणो हृषीकेशो गोविंदो गरुडध्वजः स्वाहा। गोकुलेन्द्रो महाचंद्रा सर्वरी प्रिय कारका कमलामुख लोलाक्षा पुंडरीक स्वभावः स्वाहा। दुर्वासा कपिलो भौमा सिंधु सागर संगमः गोविंदो गोपतिर्गोत्र कालिंदी प्रेम पूर्वकः स्वाहा। गोपस्वामी गोकुलेन्द्रो गोवर्धन वरप्रदः नंदादि गोकुलत्राता दाता दारिद्र भंजन स्वाहा। सर्वमंगल दाता च सर्वकाम प्रदायका आदिकर्ता महीभर्ता सर्वसागर सिंधुजा स्वाहा। गजगामी गजोद्धारी कामी काम कलानिधिः कलंकरहितश्चंद्रो बिंबास्यो बिंब सत्तमः स्वाहा। मालाकारः कृपाकारः कोकिलास्वर भूषण रामो लीलांबरो देवो हलिर्दुर्दमर्दनः स्वाहा। सहस्राक्षा पुरिभेत्ता महामारी विनाशनः शिव शिवत्तमोभेत्ता बलराति प्रपूजकः स्वाहा। कुमारी वरदायी च वरण्यो मीनकेतनः नरो नारायणो धीरो राधापतिरुधारधि स्वाहा। श्रीपति श्रीनिधि श्रीमान् मापति प्रतिराजः वृंदापति कुलग्रामी धामी ब्रह्म सनातनः स्वाहा। रेवती रमणो रामश्चंचलश्चालुरोचन रामायण शरीरोरम रामी राम श्रीपदे स्वाहा। सर्वरः सर्वरी सर्वा सर्वत्र शुभदायका राधा राधितो राधि राधा चित्त प्रमोदकः स्वाहा। राधारति सुगोपेतो राधा मोहन तत्परः राधा वशीकरो राधा हृदयांभोज खट्पदा स्वाहा। राधालिंगन सम्मोहो राधा नर्तक कौतुका राधा संजात संप्रीति राधा काम फलप्रदः स्वाहा। वृंदापति कोशनीतिः कोकशोक विनाशकः चंद्रापति चंद्रपति चंदकोदंड भंजना स्वाहा। रामो दासरथि रामो भृगुवंश समुद्भव आत्मा रामो जितक्रोधो मोहो मोहांध भजना स्वाहा। वृषभानुर्भवो भावः काश्यपै करुणानिधि कोलो हलि हलि हालि हेलि हरधर प्रिय स्वाहा। राधा मुखब्ज मार्तंडो भास्करो विरजो विधु विधिर्विधाता वरुणो वारुणो वारुणि प्रियः स्वाहा। रोहिणी हृदय आनंदी वासुदेवात्मजो बलिः लीलांबर रोहिण्यो जरासंध वधोमला स्वाहा। नागो नवाम्भो विरदो वीरः वरदो बलिः गोपतो विज विद्वान सविष्ट सनातन स्वाहा। परशुराम वचोग्राही वरग्राही शृगालः धमघोषोपदिष्टा च रथग्राही सुदर्शनः स्वाहा। वीरपत्नी यशशास्त्रा जराव्याधि विघातका द्वारकावास तत्त्वज्ञो हुताशन वरप्रदा स्वाहा। यमुना वेग संहारी नीलांबर प्रभु विभूसरासनो धन्वी गणेशो गणनायक स्वाहा। लक्ष्मणो लक्षणो लक्ष्यो रक्षो वंश विनाशना वामनी वामनी भूतो वामनो वामुनारुः स्वाहा। यशोदानंदनः कर्ता यमलार्जुन मुक्तिदः उलूखली महामानी दामबद्धि हविसमी स्वाहा। भक्तानुकारी भगवान केशवोचल धारका केशिया मधुहा मोहि वृषाशूर विघातका स्वाहा। अघासुर विनाशी च पूतना मोक्षदायका कुब्जा विनोदी भगवान कंसमृत्युर्महामखी स्वाहा। अश्वमेधो वाजपेयो गोमेधो नरमेधवान कंदर्पकोटि लावण्यश्चंद्रकोटिषु शीतला स्वाहा। वायु रविकोटि प्रतीकाशु वायुकोटि महाबला ब्रह्मा ब्रह्मांड कर्ता च कमला वांछित प्रद स्वाहा। कमला कमलाक्षाश्च कमलामुखलोलुपः कमलाव्रतधारी च कमललाभ पुरंदरः स्वाहा। सौभाग्याधिक चित्तोऽयं महामायी महोत्कटः तारकारिः सुरस्त्राता मारीचक्षोभकारकः स्वाहा। विश्वामित्र प्रियो दान्तो रामो राजीवलोचना लंकाधिपकुलध्वंसी विभीषण वरप्रदः स्वाहा। सीतानंद करो रामो वीरो वारिधि बंधना खरदूषण संहारी साकेत पूर्ववासना स्वाहा। चंद्रावली पतिकूलः केशी कंसवधोमरः माधवो मधिवा माध्वी माध्विको माधवो मधु स्वाहा। मुज्जाटवीकः मानो धेनुकार्यधरात्मजा वंशीवटविहारी च गोवर्धन वनाश्रयः स्वाहा। तथत्ताल वनोद्धेसी भाण्डारी वनशङ्कः तृणावर्तकदाकारे वृषभानुसुतापति स्वाहा। राधा प्राणसमो राधावदनाब्ज मधुव्रतः गोपीरञ्जन दैवज्ञो लीला कमल पूजितः स्वाहा। क्रीडा कमल संदोहो गोपिका प्रीतिरञ्जना रञ्जको रञ्जको रङ्गो रङ्गी रङ्गमहीरुः स्वाहा। कामा कामारि भक्तोऽयं पुराण पुरुषा कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः स्वाहा। अम्बुजो ब्रह्म साक्षीशा योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामी नदी पवन वल्लभ स्वाहा। पद्मनाभासुरः ज्येष्ठोर्ब्रह्मारुद्धहि भूषिता गणानान्त्राणकर्ता च गणेशो ग्रही लोग्रही स्वाहा। गणाश्रयो गणाध्यक्षः क्रीडो क्रीत जगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरावल्लभो द्रुहि स्वाहा। भ्रमरा कुन्तली कुन्ती सूतरक्षी महामखी यमुना वरदाता च कश्यपस्य वरप्रदा स्वाहा। शङ्खचूडवधोद्धामो गोपी रक्षण तत्परा पाच्यजन्य करो रामो त्रिरामी वनजो जय स्वाहा। फाल्गुना फाल्गुन सखो विराधवत्कारका रुक्मणी प्राणनाथश्च सत्यभामा प्रियं कर स्वाहा। कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसरो भामो भामको भ्रामको हरिः स्वाहा। सरलः शाश्वता वीरो यदुवंशी शिवात्मकः प्रद्युमनो बलकर्ता च प्रहर्ता दत्यः प्रभु स्वाहा। महाधनो महावीरो वनमाला विभूषण तुलसीदाम सौभाढ्यो जलांधर विनाशन स्वाहा। श्री वृंदावन बिहारी लाल की जय। सूरा सूर्यो मृकंडश्च भास्करो विश्वपूजिता रविस्तमो वहिन्नश्च वाडवो वडवानला स्वाहा। दैत्यदर्प विनाशी च गरुडो गरुडाग्रजा गोपीनाथो महिनाथो वृंदानाथो वरोधक स्वाहा। पंखा पंखा ये भी और वो भी धुआं पीछे का। श्री वृंदावन बिहारी लाल की जय। सूरा सूर्यो मृकंडश्च भास्करो विश्वपूजिता रविस्तमो वहिन्नश्च वाडवो वडवानला स्वाहा। दैत्यदर्प विनाशी च गरुडो गरुडाग्रजः गोपीनाथो महिनाथो वृंदानाथो वरोधक स्वाहा। प्रपंचे पंचरूपश्च लतागुल्मश्च गोपतिः गंगा च यमुनारूपो गोदावित्रवती तदा स्वाहा। कावेरी नर्मदा तापी गंडकी सरयुस्तथा राजस्तामसा सत्वी सर्वांगी सर्वलोचना स्वाहा। सुधामयो मृतमयो योगिनी वल्लभ शिवः बुद्धो बुद्धिमतां श्रेष्ठो विष्णुर्जिष्णु सचीपति स्वाहा। वंशी वंशधरो लोको विलोको मोहनाशना रवो रावो रवो रावो बालो बाल बलाक स्वाहा। शिवो रुद्रो नलो नीलो लांगली लांगलाश्रयः पारदा पावनो हंसो हंसारूढो जगत्पति स्वाहा। मोहनो मोहिनी मोहनो मायी महामायो महामखी वृषो वृषा कपिकालः काली दमनकारका स्वाहा। कुब्जा भाग्यप्रदो वीरो रजक्षयकारकः कोमलो वारुणो राजा जलजो जलधारका स्वाहा। हारकः सर्वपापघ्ना परमेष्टि पितामह खड्गधारी कृपाकारी राधारमण सुंदरा स्वाहा। द्वादशारण्य संभोगी शेषनागफणालयः कामा श्यामा शुका श्रीधः श्रीपति श्रीनिधिकृतिः स्वाहा। हरिर्हरो नरो नरो हरिर्हरो नरो नारो नरोत्तम इषुप्रियः गोपालचित्तहर्ता च कर्ता संसारतारकः स्वाहा। आदिदेवो महादेवो गौरीर्गुरुर्नाश्रयः साधुर्मधुर्विधुर्धाता भ्राता क्रूरपरायणः स्वाहा। रोलम्बी च हयग्रीवो वानरारिर्वनाश्रयः वनं वनिवनाध्यक्षो महावन्ध्यो महामुनिः स्वाहा। स्यमन्तकमणि प्राज्ञो विज्ञो विघ्नविघातकः गोवर्धनो वर्धनीयो वर्धनी वर्धनप्रियः स्वाहा। वर्धन्यो वर्धनो वर्धि वर्धन्यः सुमुखप्रियः वर्धितो वृद्धको वृद्धो वृन्दारक जनप्रियः स्वाहा। गोपाल रमणी भर्ता सांब कुष्ठ विनाशना रुक्मणी हरणा प्रेम प्रेमी चंद्रवलापति स्वाहा। श्रीकर्ता विश्वभर्ता च नरो नारायणो बलि गणो गणपतिश्चैव दत्तात्रेयो महामुनि स्वाहा। व्यासो नारायणो दिव्यो भव्यो भावुकधारकः स्वः श्रेयसां शिवं भद्रं भावुकां भाविकां शुभं स्वाहा। शुभात्मका शुभशास्ता प्रशास्ता मेघनादनः ब्राह्मण्यदेवो दीनानामुद्धारक्षणक्षमः स्वाहा। कृष्णा कमलपत्राक्षा कृष्णकमललोचना कृष्णा कामी सदा कृष्णा समस्त प्रिय कारका स्वाहा। नंदो नंदी महानंदी मादी मादन काकिली मिली हिली गिली गोली गोलो गोलालयो गुली स्वाहा। गुग्गली मारकी साखी वट्टः पिप्पलकाकृतिः मलिक्षः कालहर्ता च यशोदाय च एव च स्वाहा। अच्युतः केशवो विष्णुर्हरिर्सत्यो जनार्दनः हंसो नारायणो लीलो नीलो भक्तिपरायण स्वाहा। जानकी वल्लभो रामो वीरामो विघ्ननाशना सहस्रांशुर्महाभानुर्वीरबाहु महोदधि स्वाहा। समुद्रोऽब्धिकुपाराः पारावारः सरित्पतिः गोकुलानन्दकारी च प्रतिज्ञा परिपालकः स्वाहा। सदा रामः कृपा रामो महारामो धनुर्धरः पर्वतः पर्वताकारो गयो गेयो द्विजप्रियः स्वाहा। कम्बलाश्वतरो रामो रामायण प्रवर्तकाध्योर्दिवो दिवसो दिव्यो भव्यो भावी भयापवा स्वाहा। पार्वती भाग्य सहितो भ्राता लक्ष्मी विलासवान विलासी साहसी सर्वी गर्वी गर्वितलोचना स्वाहा। मुरारिलोकधर्मज्ञो जीवनो जीवनान्तका यमो यमादिर्यमनो यामी याम विधायका स्वाहा। वंसुली पांसुली पांसुर पांडुरंजन वल्लभा ललिता चंद्रिका माली माली मालांबुजाश्रय स्वाहा। अंबुजाक्षो महायक्षो दक्षचिंतामणि प्रभुः मणिर्दिनमणिश्चैव केदारो भद्राश्रय स्वाहा। बदरीवन संप्रीतो व्यासा सत्यवती सुतः अमरारिर्निहन्ता च सुधा सिन्धुर्विधूदया स्वाहा। चंद्रो रवि शिवासूली चक्री चैव गदाधरा श्रीकर्ता श्रीपति श्रीदासे श्रीदेवो देवकी सुतः स्वाहा। श्रीपति पुंडरीकाक्षा पद्मनाभो जगत्पति वासुदेवो परमेयात्मा केशवो गरुडध्वज स्वाहा। नारायण परम धामं देवदेवो महेश्वरा चक्रपाणि कलापूर्णो वेदवेद्यो दयानिधि स्वाहा। भगवान सर्वभूतेषु गोपाला सर्वपालका अनंतो निर्गुणोऽनंतो निर्विकल्पो निरंजनः स्वाहा। निराधारो निराकारो निराभासो निराश्रयः पुरुषः प्रणवातीतो मुकुन्दः परमेश्वरः स्वाहा। षण्वानि सर्वभौमो वैकुंठ भक्तवत्सला विष्णुर्दामोदरः कृष्णो माधवो मथुरापति स्वाहा। देवकी गर्भ संभूतो यशोदा वत्सलो हरि शिवाशंकर्षण संभुर्भूतनाथो दिवस्पति स्वाहा। अव्ययः सर्वधर्मज्ञो निर्मलो निरुपद्रवः निर्वाणनायको नित्यो नीलजीतमुत्सन्निभिः स्वाहा। कलाक्षयश्च सर्वज्ञः कमलारूपतत्परः ऋषिकेशपीतवासो वासुदेव प्रियात्मजः स्वाहा। नन्दगोपकुमारार्यो नवनीताशनः प्रभुः पुराणपुरुषा सृष्टा सङ्गपाणि सुविक्रमः स्वाहा। अनिरुद्धश्चक्ररथः शार्गपाणिश्चतुर्भुजः गदाधरः सुरार्तिघ्नो गोविन्दो नन्दकायुधः स्वाहा। वृन्दावनचरः सौरिर्वेणुवाद्यविशारदः तृणावर्तान्तको भीमो साहसो बहुविक्रमः स्वाहा। सकटासुरसंहारी बकासुरविनाशना धेरुकारि संघाता पूतनारिण्यकेसरी स्वाहा। पितामहो गुरुः साक्षी प्रत्यागात्मा सदाशिवः अप्रमेय प्रभु प्राज्ञो प्रत्यक्ष स्वप्नवर्धनः स्वाहा। धन्यो मान्यो भवो भावो धीरः शान्तो जगद्गुरुः अन्तर्यामीश्वरो दिव्यो देवज्ञो देवता गुरुः स्वाहा। क्षीराब्दे जनो धाता लक्ष्मीवान् लक्ष्मणाग्रजा धातीपतिरमेयात्मा चंद्रशेखर पूजिता स्वाहा। लोकसाक्षी जगच्चक्षु पुण्यचरित्र कीर्तना कोटि मन्मथ सौंदर्यो जगन्मोहन विग्रह स्वाहा। मंदस्थितम गोपो गोपिका परिवेष्टिता फुल्लारी विन्दनयनश्चाडरान्ध्र निशूद्र स्वाहा। इंदीवरदलश्यामो बर्हि बरहावतंसका मुरली निनादहालादो दिव्यमाल्या माल्याम्बराश्रय स्वाहा। सुकपोल युगः शुभ्र युगलः सुललाटका कम्बग्रीवो विशालाक्षो लक्ष्मीवान् शुभलक्ष्मणः स्वाहा। पीनवक्षाश्चतुर्बाहुश्चतुर्मूर्तिस्त्रिविक्रमः कलङ्कारहिता शुद्धो दुष्टशत्रुर्निबर्हणः स्वाहा। किरीटकुण्डलधरः कटकाङ्गदमण्डितः मुद्रिकाभरणोपेता कटिसूत्रविराजितः स्वाहा। मञ्जीररञ्जितपदः सर्वाभरणभूषितः विन्यस्तपादयुगुलो दिव्यमङ्गलविग्रहः स्वाहा। गोपिकानयनानन्दा पूर्णचन्द्रनिभानना समस्तजगदानन्दः सुन्दरो लोकनन्दनः स्वाहा। यमुनातीरसञ्चारी राधामन्मथ वैभवा गोपीनारी नारी प्रियोदान्तो गोपीवस्त्रापहारका स्वाहा। शृङ्गारमूर्ति श्रीधामा तारको मूलकारणं सृष्टिसंरक्षणोपाय क्रूरासुरविभञ्जना स्वाहा। नरकासुरहारी च मुरारिर्वैरिमर्दना अदितेय प्रियो दैत्य भीकरस्येन्दुशेखरा स्वाहा। जरासन्धकुलध्वंसी कंसराति सुविक्रमः पुण्यश्लोककीर्तनीयो यादवेन्द्रो जगन्नुतः स्वाहा। रुक्मणी रमणा सत्यभामा जाम्बवती प्रिया मित्रविन्दनाग्नजीति लक्ष्मणा समुपादिता स्वाहा। सुधाकर कुले जातो ननंत प्रबल विक्रम सर्वसौभाग्य संपन्नो द्वारकायाम उपस्थितः स्वाहा। भद्रासुर्यासुतारातो लीला मानस विग्रह सहस्रषोडश सहस्रिशो भोगमोक्षेकदायक स्वाहा। वेदांत वेद्या संवेदो वैद्य ब्रह्मांड नायका गोवर्धन धरो नाथा सर्वजीवदयापरा स्वाहा। मूर्तिमान सर्वभूतात्मा आर्तत्राण परायण सर्वज्ञा सर्वसुलभा सर्वशास्त्र विशारद स्वाहा। षड्गुणैश्वर्य संपन्न पूर्णकामो धुरंधर महानुभाव कैवल्यदायको लोकनायक स्वाहा। आदिमध्यांतरहिता शुद्ध सात्विक विग्रह आसमानः समस्तात्मा शरणागत वत्सला स्वाहा। उत्पत्ति स्थिति संहार कारणं सर्वकारणं गंभीर सर्वभावज्ञा सच्चिदानंद विग्रह स्वाहा। विश्वक्सेन सत्यसंधम सत्यवान सत्य विक्रमः सत्यव्रतः सत्यसंगम सर्वधर्म परायण स्वाहा। अपन्नार्ति प्रशमनो द्रौपदी मान रक्षका कंदर्प जनका प्राज्ञो जगन्नाटक वैभव स्वाहा। भक्तिवश्यो गुणातीता सर्वैश्वर्य प्रदायका धमघोष सुतद्वेषी बाणबाहु विखंडना स्वाहा। भीष्म भक्ति प्रदो दिव्यः कौरवान्वयनाशना कौन्तेय प्रियबन्धुश्च पार्थस्यानन्दन सारथि स्वाहा। नारसिंहो महावीर स्तंभजातो महाबला प्रहलादवर्धा सत्यो देवपूज्यो भयंकर स्वाहा। उपेन्द्र इंद्रावर्जो वामनो बलिवन्दनः गजेन्द्र वरदः स्वामी सर्वदेव नमस्कृतः स्वाहा। शेषपर्यंक शयनो वैनते रथो जयि अव्याहत बलैश्वर्य संपन्नः पूर्णमानसः स्वाहा। योगेश्वरेश्वरः साक्षी क्षेत्रज्ञो ज्ञानदायक योगी हित पंकजावासो योगमाया समन्वितः स्वाहा। नादबिन्दुकलातीतश्चतुर्वर्ग फलप्रदा सुस्मणा मार्ग संचारी संदेहास्यंतर संस्थितः स्वाहा। देहेन्द्रिय मना प्राण साक्षी चेद प्रसादकः सूक्ष्म सर्वगतो देहि ज्ञानदर्पण गोचर स्वाहा। तत्त्वात्रयात्मको व्यक्तः कुंडली समुपाश्रितः ब्राह्मण्या सर्वधर्मज्ञा शान्तो दन्तो गतक्लमः स्वाहा। श्रीनिवासा सदानन्दो विश्वमूर्तिर्महाप्रभुः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपातः स्वाहा। समस्त भुवनाधारा समस्त प्राणरक्षका समस्त सर्वभावज्ञो गोपिका प्राणवल्लभ स्वाहा। नित्योत्सवो नित्यसौख्यो नित्यश्रीर्नित्यमङ्गल विहूर्जिता जगन्नाथ श्रीवैकुण्ठपुराधिप स्वाहा। पूर्णानंद घनीभूतो गोपवेश धरो हरिः कपाल कुसुमश्यामा कोमल शांत विग्रह स्वाहा। गोपांगनावृतोऽनन्तो वृन्दावन समाश्रय वेणुवादरता श्रेष्ठो देवानां हितकारकः स्वाहा। बालक्रीडा समासक्तो नवनीतस्य तस्करः गोपालकामणिजारस्जोर्जारशिखामणि स्वाहा। परम ज्योतिः पराकाशः परावासः परिस्फुटः अष्टादशाक्षरो मन्त्रो व्यापको लोकपावनः स्वाहा। सप्तकोटि महामंत्र शेखरो देवशेखरः विज्ञान ज्ञान संधानस्तेजो राशिर्जगत्पतिः स्वाहा। भक्तलोक प्रसन्नात्मा भक्तमंदार विग्रहः भक्तदारिद्र्य दमनो भक्तानां प्रीतिदायकः स्वाहा। भक्ताधीनमनः पूज्यो भक्तलोक शिवंकरः भक्ताभीष्टप्रदा सर्वा भक्त्याधोध्य निकीर्तनः स्वाहा। अपार करुणा सिंधुर भगवान भक्तत्परा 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 स्वाहा। अपार करुणा सिंधुर भगवान भक्तत्परा। इति श्री सम्मोहन तंत्रे पार्वती ईश्वर संवादे श्री गोपाल सहस्रनाम्ना स्तोत्रम संपूर्ण स्वाहा। जलेन शीतलकर्णेन प्राणार्थे उत्तरापोषणार्थे आचमनीयं जलं समर्पयामि। बोले श्री वृंदावन बिहारी लाल की जय। चावल है ना यहाँ पे पड़ा हुआ है, बस भागवत जी की आहुति होगी उसके बाद हो जाएगा। थोड़ा साइड में रख लो, अगर बचता है तो उसको पूरा मत डालो किसी को। एक मत डालना, चारों तरफ से घुमा। आपको कौन सा है? हो गया पूरा? कितना उसको रखेगा पहले भाई? इनके पास नहीं होगा, थोड़ा थोड़ा सा कल और ले लेंगे। ये बनाएंगे नहीं, ये हो गया। चलो ये भी डालना है। जाती है। इसमें तो ना ज्योति भाभी जाती थी। लो चाची। ए भाई तू इधर इधर कौन बोला, इधर आ तू, इधर बैठ। बोलिए भागवत भगवान की जय। सच्चिदानंद रूपाय विश्वोत्पत्त्यादि हेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः स्वाहा। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः स्वाहा। कृष्णाय वासुदेवाय देवकीनंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः स्वाहा। नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजांग्रे स्वाहा। नारायण परा वेदा नारायण परामकः नारायण परा योगा नारायण परा क्रिया नारायण परम ज्ञानम नारायण परा तपः नारायण परो धर्मो नारायण परगति स्वाहा। बर्हापीठं नटवरवपुः कर्णयो कर्णिकारम बिभ्रद्वासग्न कपेशं वैजयन्तीं च मालं रन्ध्रान् वेणुरधरसुधिया पूरेण गोपवृन्दैर्वृन्दारण्यं सपतरमणं प्राभिसद्गीतकीर्तयः स्वाहा। श्रवणं कीर्तनं विष्णो स्मरणं पादसेवनम् अर्चनं वन्दनं दास्यं सांख्यमात्मनिवेदनं स्वाहा। सत्याव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यामृत सत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्ना स्वाहा। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनस्य तम नमामि हरिं परं तम नमामि हरिं परं स्वाहा। बोले भागवत भगवान की जय। जलेन शीतलकर्णेन प्राणात्युत्तराभूषणार्थे आचमनीयं जलम समर्पयामि। अब सिर्फ पितरों की आहुति होगी और कोई आहुति नहीं देंगे, सिर्फ घी की आहुति होगी, ठीक है। आहुति करेंगे स्वाहा की जगह स्वधा कहेंगे, ठीक है। जो तर्पण करते वो कहेंगे अपने पितरों के नाम से, है ना, जो सबसे बड़े। स्वाहा की जगह स्वधा कहेंगे, ऐसा ना देने की बजाय ऐसा देंगे, ठीक है। 3 बार देना है आपको, ऐसा बस। फिर उसके बाद इसको आगे बढ़ा देंगे, फिर ऐसा बाकी सब कर देंगे, है ना। और रखे रहो। आप कोई नहीं करना, सिर्फ घी की आहुति होगी, भैया लोग करेंगे, सिर्फ जेंट्स करेंगे, लेडीज से कोई नहीं, ठीक है। बोलिए पितृनारायण भगवान की जय। द्रोण्यस्त्र विप्लुष्टमिदं मदंगं संतान बीजं कुरु पांडवानां जुगोपकुक्षिं गत आतचक्रो मातुश्च मे यः शरणं गताय। ओम पितृनारायण नमः स्वधा। ओम पितृनारायण नमः स्वधा। ओम पितृनारायण नमः स्वधा। बोलिए पितृनारायण भगवान की जय। आगे ओम पितृनारायण नमः स्वधा। ओम पितृनारायण नमः स्वधा। ओम पितृनारायण नमः स्वधा। आगे आ जाइए भैया, कहाँ से बन जाए आपको थोड़ा सा आ जाएगा, वैसे शुरुआ लंबा है, बन जाएगा। ओम पितृनारायण नमः स्वधा। ओम पितृनारायण नमः स्वधा। ओम पितृनारायण नमः स्वधा। हो गया तीन। ये हटाओ ना, ये हटाओ ना, बनेगा नहीं बनेगा। रुको रुको रुको, इसका एक दोना दो उनको, खाली खाली दोना में ऐसा उल्टा ही देंगे भैया, जो करते होंगे पितृ का तर्पण है ना, ये भैया को भी दे देना उसके बाद, ठीक है। वो जो पीछे बैठे हैं, एक ही दोने में करो, सभी एक ही दोने में करो, वो एक साथ चले जाएगा, ठीक है। ओम पितृनारायण नमः स्वधा। ओम पितृनारायण नमः स्वधा। ओम पितृनारायण नमः स्वधा। आगे दे दीजिए। ओम पितृनारायण नमः स्वधा। ओम पितृनारायण नमः स्वधा। ओम पितृनारायण नमः स्वधा। आगे बढ़ा दीजिए भैया। उसको तो घी भी नहीं आया भैया, लेकिन ओम पितृनारायण नमः स्वधा। भैया ओम पितृनारायण नमः स्वधा। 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 जलेन शीतलकर्णेन प्राणाते उत्तराभूषणार्थे आचमनीयं जलं समर्पयामि। बोले पितृनारायण भगवान की जय। अब सभी को आहुति करेंगे, तीन आहुति अपने कुलदेवी के नाम से, तीन आहुति अपने कुल देवता के नाम से, जो भी उनका नाम होगा मन में लेकर स्वाहा करते जाएंगे। आत्मा कुल देवताय नमः स्वाहा। भैया आप करेंगे। आत्मा कुल देवताय नमः स्वाहा। आत्मना कुल देवताय नमः स्वाहा। आत्मना कुल दिव्ये नमः स्वाहा। आत्मना कुल दिव्ये नमः स्वाहा। आत्मना कुल दिव्ये नमः स्वाहा। जो गुरु मंत्र लिए होंगे वो अपने गुरु मंत्र से आहुति करेंगे, और जिनके पास गुरु मंत्र नहीं होगा वो ओम नमो भगवते वासुदेवाय कह के स्वाहा करेंगे। ओम नमो भगवते वासुदेवाय कह के स्वाहा करेंगे। स्वाहा स्वाहा। स्वाहा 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 स्वाहा। बोले सदगुरुदेव भगवान की जय, श्री यज्ञ नारायण भगवान की जय। जलेन सहित प्राणार्थे उत्तराभूषणार्थे आचमनीयम जलम समर्पयामि। सभी कोई अपने स्थान में खड़े हो जाएंगे पूर्णाहुति के लिए। जो शेष बच गया है साकल्य उसको अपने हाथ में पूरा रख लेंगे और जो हो गया है उसको किनारे रख देंगे, हवन कुंड में नहीं डालेंगे। जितनी आहुति हो गई है उसको अलग किनारे रख लेंगे, जो है उसको शेष रख लेंगे बस। स्वाहा कहने पे भैया ये सभी आप लोग बारी बारी से हाथ लगा लगा के देते जाइए, हाथ लगा के देते जाओ। पूर्णाहुति का नरियल है भैया। स्वाहा कहने पे नरियल गोला बीच अग्नि में रख देंगे। बोलिए वृंदावन बिहारी लाल की जय। अनादिमाद्यं पुरुषोत्तमोत्तमं श्री कृष्ण चंद्रमनिज भक्त वत्सलम स्वयं त्वसंख्याण्डपतिं परात्परं राधापतिं त्वां शरणं व्रजाम्यहं। मधुर मधुरमेतत् मङ्गलं मङ्गलानां सकल निगम वल्ले सतफलम चित स्वरूपम सकित परिगीतम श्रद्धया हेलया वा भृगुनरवर मात्रं तारये कृष्ण नाम। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जय मुदीरयेत्। बोलिए भागवत भगवान की जय। स्वाहा। अरे नरियल गोला रखो, रुक जाओ रुक जाओ रुक जाओ रुक जाओ रुक जाओ, डालना अभी, रुक जाओ। स्वाहा। ऊपर करते जा, हाइट को ऊपर नहीं जा। स्वाहा। पूरा गिरा दो, पूरा खत्म कर दो उसको। स्वाहा। बोलिए यज्ञ नारायण भगवान के जय। जलेन शीतल कर्णेन प्राणार्थे उत्तराभूषणार्थे आचमनीयम जलम समर्पयामि। धीरे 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 धीरे। हरि ओम चंद्रमा मनसो जातश्चक्षो सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। महाराज थोड़ा सा हटेंगे। बोलिए यज्ञ नारायण भगवान की जय। ओम जय जगदीश हरे स्वामी जय जगन्नाथ हरे। भक्त जनों के संकट, दास जनों के संकट क्षण में दूर करे। ओम जय जगदीश हरे। माता पिता तुम मेरे, शरण गहु मैं किसके? स्वामी शरण गहु मैं किसके? तुम बिना और ना दूजा, प्रभु बिना और ना दूजा इसकी। ओम जय जगदीश हरे। मात पिता तुम मेरे, शरण गहु मैं किसके? स्वामी शरण गहु मैं किसके? तुम बिना और ना दूजा, प्रभु बिना और ना दूजा, आस करूँ मैं जिसकी। ओम जय जगदीश हरे। तुम पूर्ण परमात्मा, तुम अंतरयामी स्वामी, तुम अंतरयामी। पार ब्रह्म परमेश्वर, जगत पिता जगदीश्वर, तुम सबके स्वामी। ओम जय जगदीश हरे। तुम करुणा के सागर, तुम पालन करता स्वामी, तुम पालन कर खल कामी, मैं सेवक तुम स्वामी, कृपा करो भरता। ओम जय। भगवती प्राणपति स्वामी स्वामी। किस विध मिलो दयामय, किस विध मिलो कृपामय, तुमको मैं कुमति। ओम जय जगदीश हरे। दीन बंधु दुख हरता, तुम ठाकुर मेरे स्वामी, तुम रक्षक मेरे। अपने हाथ उठाओ बढ़ाओ, द्वार पड़ा मैं तेरे। ओम जय जगदीश हरे। विषय विकार मिटाओ, पाप हरो देवा स्वामी, कष्ट हरो देवा। श्रद्धा भक्ति बढ़ाओ, श्रद्धा प्रेम जगाओ, संतन के सेवा। ओम जय जगदीश हरे। श्री यज्ञ नारायण जी की आरती जो कोई नर गावे, स्वामी प्रेम सहित गावे। कहत शिवानंद स्वामी, भजत भोलानंद स्वामी, वांछित फल पावे। ओम जय जगदीश, ओम जय जगदीश हरे स्वामी, जय जगन्नाथ हरे स्वामी, जय दीनानाथ हरे स्वामी, जय बद्रीनाथ हरे। भक्त जनों के संकट, दास जनों के संकट क्षण में दूर करे। ओम जय जगदीश हरे, ओम जय जगदीश हरे, ओम जय जगदीश हरे। कर्पूर गौरम करुणावतारम, संसार सारम भुजगेन्द्रहारम, सदा वसंतम हृदयारविंदे, भवं भवानी सहितं नमामि। कुलितालकाले कपालमालां चितशेखराय, दिव्यांबराय च दिगंबराय, नमः शिवाय, ओम नमः शिवाय। हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे। हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे। हरे कृष्णा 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 हरे हरे। हरि ओम। यज्ञेन यज्ञमय जन्त देवास्तानि धर्माणि प्रथमान्यासन्नते हराकं महिमानः सजन्त यत्र पूर्वे साध्या सन्ति देवा। सेवन्ति कावकुल चम्पक पाटलाब्जे पुण्णाद् गजाति करवीर रसाल पुष्पे बिलव प्रवाल तुलसे दलमञ्जलिर्भि त्वं पूजयामि जगदीश्वर मे प्रसीद। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना मावनुषित्सभावत् करोति यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं भजे। श्रीधरं माधवं गोपिकावल्लभं श्रीजानकीनायकं श्रीरामचन्द्रं भजे। राधिकानायकं श्रीकृष्णचन्द्रं भजे। लक्ष्मीनायकं श्रीनारायणं भजे। हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे। हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे। नाना सुगंधि पुष्पाणि यथा कालद भवानि च पुष्पांजलिर्मया दत्तं गृहणां परमेश्वर गृहणां जगदीश्वर। अत श्रीमंत्र पुष्पांजलिं समर्पयामि। प्रेम से कहिए श्री वृंदावन बिहारी लाल की जय, श्री राधा रानी सरकार की जय, श्रीमद्भागवत महापुराण की जय, श्री सप्ताह ज्ञान यज्ञ की जय, श्री सद्गुरुदेव भगवान की जय। धर्म की जय हो, अधर्म का नाश हो, प्राणियों में सद्भावना हो, विश्व का कल्याण हो, गौ माता की जय हो, गौ हत्या बंद हो, सत्य सनातन धर्म की जय। जय जय श्री राधे, जय जय श्री राधे, जय जय श्री राधे श्याम। विजय भव, विजय भव, विजय भव। दर्शन करेंगे, प्रसाद लेंगे। पाप हम पाप कर्मा हम पाप पाप पाप।